जदाधरं पाण्डुरङ्गमः शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयनमो ते श्रीदत्तात्रेयस्तोत्र मन्त्रस्य भगवान्नारदर्श अनुष्टुच्छन्दः श्रीदत्त परमात्मा देवता श्रीदत्त प्रीत्यर्थे जपे विनियोगः जगदुत्पत्तिकर्प्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च मूर्ते दत्तात्रेय नमोऽस्तु कर्पूरतान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु स्वदीर्घकृशस्थूलनाम गोत्रविववर्जिता पञ्चभूतैकदीप्ताय दत्तात्रेय यज्ञभोक्ते च यज्ञाय यज्ञरूपधराय च यज्ञ प्रियाय सिद्धाय दत्तात्रेय नमो हस्तुते आदौ ब्रह्मा मध्यविष्णुरन्ते देवः शिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमो हस्तुते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रन्धाय दत्तात्रेय नमोऽस्तु ते जम्बुद्वीपमहाक्षेत्रमाता पुरनिवासिने जयमानसताम् देवदत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं हे मम यङ्करे नानास्वादम् वि भिक्षा दत्तात्रेय नमोऽस्तु ते ंहज्ञानमयी मुद्रावस्त्रे चाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रे नमोऽस्तु ते अवधूत सदानन्दपरब्रह्मस्वरूपिणे विदेहदेहरु पाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाणे वनमाला सुकन्धर यज्ञसूत्रधर ब्रह्मम् दत्तात्रेणमोऽस्तु ते क्षरस्वरूपाय परात्परतराय च दत्त मुक्तिपरस्तोत्र दत्तात्रे नमोऽस्तु ते तत्तविद्याध्यलक्ष्मीश दत्त गुणनिर्गुणरूपाय दत्तात्रे नमोऽस्तु ते शत्रुनाशकरम् स्तोत्रम् जानविज्ञानदायकम् सर्वपापं शमं याति दत्तात्रेय नमोऽस्तु ते स्तोत्रं स्तोत्रम् महद्दिव्यम् दत्त प्रत्यक्षकारकम् दत्तात्रेयप्रसादाचनारदेन प्रकीर्तितम्